गुरुभ्यो नमः हरिः ओम् अपवित्र पवित्रो भादर्भावस्ताङ्गतोऽपि वा यत्तरेत् पुण्डरीकाक्षं दवाक्षाब्दन्तरस्तुतिः पुण्डरीकाक्ष नमः हस्तं प्रक्षाल्य आचम्यावों गतवा जत्ताः यस्य भो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः समुत्करणार्थं धाम सर्वधो जयमङ्गलम् शुक्लां वरधरं विष्णुं चतुर्भुजं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते देहरेकमुस्मरामि यत्र योगीश्वरः कृष्णो यत्र भारतो धनुर्धरः तत्र श्रीविजयोर्भूति ध्रुवानीतिमतिर्ममः श्रुते सकलकल्याणी भाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि हरणं धनिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् एषा मृदुस्व भगवान् मङ्गलाय धनन्दरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्चामो हृदयस्थो जनार्दनः आपदामपहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भुजो भुजो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सजीवरन्तराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः अपवित्र पवित्र भादर्भावस्ताङ्गतविभा यत्परेत् पुण्डरीकाक्षं दवाक्षाब्दन्तरस्वजिः पुण्डरीकाक्ष चर्मः हस्तं प्रक्षाल्य आचम्यावहं गतवदत्ताः नारायणाजत्ताः माधवाजत्ताः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करशराय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः भूपेन्द्राय नमः हरहे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एते शापविरोधिनः ब्रह्म कर्म समारभेत् ओं भूः अंतर्गुण प्राणायामं చేయండి ओं भूः वं भवः वं तवः वं महः वं जनः वं तवः ओं धत्यं वं तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ఓమాపో జ్యోతిరసోమృతం బ్రహ్మవోద్భవస్వరం అందరూ కూడా మమ అనుకోండి ఉపాత్తాదృతక్షయద్వారా పరమేశ్వరీ ముఖ్యశ్చ పరమేశ్వరీ ప్రైత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోః రాజ్ఞయా